योमशिव तमरसः तस्य भाजयसेनः पुषादेवमातनः तस्मा अलङ्गमामो यस्य क्षया जन्मता पापो ज्ञता जनः दिलस्विवरदयोग भोगानमः श्रुतोदकेन स्थापयामि विश्वत मधुस्ने वा वाच से श्रीलक्ष्मी वन देव गोगा नतिम स्वामी क्षीरे स्नापयामे आप्याय तोते विश्वपने वा वाजस् संघतेमी वनदेव गोगा नतिम स्वामी निर्मा श्री स्थापया मे आप्यात मे तो विश्वस्व मनोषण पवा वाचस संगते लक्ष्मी वराजर गोगा नृम स्वामी नम क्षीरेण स्थापया मे आप विश्वतस्व मनोष्ण पवा वाचस संगते

बाबाचस्ंगते श्रीलक्ष्मीवराज भोगान तुलस्वामी नमह क्षीरे ने आप्याये तो मधुष ब बाबाचस्ंगते श्रीलक्ष्मीवराजे भोगानशस्वामी नमह क्षीरे नया आप्याये तो यं पमावाजस्य सङ्गते श्रीलक्ष्मीवरदयोग भुगामस्वाग्निमः क्षीरेण सपयामे राजादिराजाय प्रदयतारिणेः नमो वयं वयनाय कुर्महे तमेकामान् कामकामाय मह्यं कामेश्वर वैश्वाणो ददातु प्रेणाय वैश्वामनाय

पिष्टवस्वस्य वाजिनः सुरविनो मुखाकरते प्राणदायो गं सिताविषत श्रीलक्ष्मीवरद योगभोगा न किमस्वामिव्या स्थापयामि तदिक्रावृषं पिष्टभ्वस्य वाजिनः सुरविनो मुकाकरते प्राणदायो गं सिताविषते वै लक्ष्मीवनदेव भोगा न तुमस्वामि नमः सत्यास्तपयामे तदिक्राव अकाविषम् इष्टिनः पुन दिन मुकाकरते प्राणदायो मं शिताविशत वै लक्ष्मीवनदेव भोगानमस्वामि नमः सत्यास्तापयामि तदिक्रामकालम् प्राणदाय त्वं सिता विषत मे लक्ष्मीवरेव भगवान् नमः सत्यास्थापयामि तदित्रावयनवकारं कृष्णदशवस्य वादिनः सुरविनो मुकाकर प्राणदाय त्वं श्रीलक्ष्मीवराज भोगालतुमस्वामिषं वाजिनः पुराणसायोगं सिताविषते श्रीलक्ष्मीवराज योग भोगालतुमस्वामिस्ता प्रयामे गजे स्थानाङ्के मंगल नाम तर्षयामे यज्ञना यज्ञमय जं सो देवाः तानि धर्मालि प्रथमान्या सन्नते हनार्गम परिमान पूर्वे साध्या पूर्वे साध्यान्ति देवाः श्रेयस्य वराजा योगा रुद्रात्म स्वमी नमः प्रदे मंगल मंगलादिराजनम

हे ज्योति देववत् सरितो पुनः स्वचित्रेणा पवित्रेणवतो लक्ष्मीभिः श्रीलक्ष्मीवराजयोग योगेन किमस्वामि निर्मः परितेन प्रापयामि ॐ शुक्रमसि ज्योतिरसि हे ज्योति देववत् सरितो पुनः त्वचित्रैणा परत्रेनो सूर्य लक्ष्मी लक्ष्मीवन योग योगी नवनी नापयामी नवनीत स्थान मंगलनीराजनम दर्शयामे रो पूर्ण दादा मधुभ्यवसने ब्रह्म से

मधुवाताय चे मधुक्षरं चिन्दवः मा दीन सन्तोषदे मधुनाता मधुपुष्पाचे व्रजः मधुज तु नीता मधु माधवनस्मदे मधु माधो मस्तुसूर्यः मा दीर्घाव भगवान्तु नः मधु मधु श्रीलक्ष्मीवरदयोग मस्वामी निर्मा मधुना स्ना मंगलधीराजनम दर्शयामें हमस प्रचोदयात श्रीलक्ष्मीवर भोगन सिमस्वा मधुस्ना मंगलधीराजनम दर्शयामे

स्वादुर्मित्राय वरुणायुवायुवे बृहस्पतये मधुमा अदाभ्यः श्रीलक्ष्मीवरादा योगा योगा न नमः शकरेण स्थापयामि स्वादुपवस्व स्वा दिव्याय जन्मने स्वादुन्द्राय स्वहवेतु नाम्नः स्वादुर्मित्राय वरुणायुवायुवे बृहस्पतये मधुमा अदाभ्यः शकर स्थापया मे शकर मंगल निराजन नारायणाय विमहे वासुदेवाय धीमहे तन्ना विष्णु प्रचोदयाते लक्ष्मी वरद योग नरसिंह स्वामी नमः शकर स्नानान्ते मंगल निराजन दर्शया स्नानान्ते शुद्धोदकेन स्नापयामि

नारिकेड़ पलोद के नस्ता सयामे ओम या पलने या पला पुष्पया च पुष्पिणे हे रहस्यपदे गुम्मा सहा श्री लक्ष्मी वरदेव भगवान नरसिंह स्वामी नमः नारिकेड़ पलोद के नस्ता पयामे योगे योगे तवत्सरम वाजे वाजे, वाजे, वाजे अवामहे

चोदया आते योगा श्रीलक्तिमस्वामी नम फलपंचास्पयामी ओं भूपुवस्वित्रुह्यम भगवदेव से धीमे धि योग न प्रचोद आते श्रीलक्ष्मी वरद योग्वामी नमह प्रपञ्चामृतेन स्नापयामि ॐ भूमस्वः तत्सु हैन्यं भगवद्देवस्य धीमहि नः प्रचोदयात् आदय प्रपञ्चामृतेन वेदाहमे तं पुरुषं महान्तम् आदित्यवर्णं तमक स्वपाद सर्वाणि भूपाणि विचित्रशीनः

श्री लक्ष्मीवराज योग भोगा न स्वामि निर्मः फलपञ्चामृतेन स्थानान्ते मङ्गलनीराजनं दर्शयामि फलपञ्चामृतेन स्थानान्ते शुद्धोदकेन स्नापयामि